सहस्रदल परिणत महापद्मस्य पूर्वाधीशानान्तदलेषु विमलाद्यष्टभिः परिवृतः कर्णिकोपरि सात्विकादित्रयान्विते तदुपरि अग्निमण्डलादिमण्डलत्रये ऋग्यजुस्सामाधर्वाङ्गिरे अखिल जगन्मातृश्रीभूनीलाभिः परिसेव्यमानस्य प्राच्यादेशान पर्यन्तं वासुदेवादिमूर्तिभिस्तेषां शक्तिभिः परिसेव्यमानस्य तद्बहिः आदिवराजाद्यष्टविष्टे विद्येश्वरैः परिसेव्यमानस्य सुदर्शनादि दिव्यायुधधारभिः परिसेव्यमानस्य तद्बहिः अनन्तगरुड विश्वक्सेनादिनित्यैः परिसेव्यमानस्य द्वाराध्यक्षैः चण्डादिद्वारपालैः परिसेव्यमानस्य तद्बहिः इन्द्राद्यष्टलोकपालैः परिसेव्यमानस्य कुमुदाद्यष्टपार्षदेश्वरैः परिसेव्यमानस्य तद्बहिः परितः पञ्चकालपरायणैः भगवच्छेषकर्मनिष्ठैः सालोक्यादिपदस्थितैः नित्यतृप्तैः परिसेव्यमानस्य अखिल जगत्सृष्टिस्थितिसंहारकारणकर्तृभूतस्य वासुदेवस्य शङ्खचक्रगदाशार्ङ्गकृपाण पञ्चायुधधरस्य दिव्यरत्नखचितकेयूरहारनूपुरकौस्तुभमणिकुण्डलमण्डित श्रीदेवदेवस्य श्रीमन्नारायणदयावतीर्णकासारभूतमहदाक्वय भक्तिसारषडगोपकुलशेखर विष्णुचित्तभक्ताङ्घ्रिरेणु परकालादिदिव्यसूरिभिः आचार्य पङ्कजाक्षराममिश्रयामन गोष्ठे पूर्णवररङ्गकाञ्चे पूर्णादे ज्ञानसूरिभिः रामानुजादिस्वाचार्यवर्यैः भृगपुलस्य पुत्तम्भिते लोकालोकाचलबलयुते सुरासर्पिर्दक्षेरस्वादोदकार्णव परिवृत जम्बोप्लक्षकुतक्रौञ्च शाकजाल्मले पुष्कराख्य सप्तद्वेपदेपिते इन्द्रकशेरुताम्रकभस्ति गन्धर्वनागसौम्यवारण भरतखण्डाक्य कदलिकारण्य नैमिषारण्य नहुषारण्य जम्बुकारण्य सख्यारण्येते अयोध्या मथुरा माया काशी काञ्ची अवन्तिका द्वारकापुरी इत्यादि महापुण्यनगरोभिरुपशोभिते तत्कुलाचलेभ्यः